ॐ अथ शतरुद्राध्यायः। श्रीरामेश्वर महादेव देवताय नमः। ॐ नमस्ते रुद्रमन्नव उततो ईशवे नमः। बाहुभ्यां मुतते नमः। ॐ नमो शिवाय। हर हर महादेव भवानी शंकर रामेश्वराय नमः। ॐ जाते रुद्र शिवातनु रघोरावदासिनी तया नया स्वां संतमया गिरिशन्ता विजागसिः। ॐ नमः शिवाय रामेश्वराय। ॐ जामि शृङ्गिरिसन्तहस्ते बिभर्ष्यस्तवे शिवाङ्गिरित्रातं कुर्वांसिः पुरुषं जगत्। हरि ओं नमः शिवाय रामेश्वराय। ओं नमस्ते आयुधायानुत्तताय धुष्णवे उभाभ्यामुतते नमः बाहुभ्यां तव धन्वने। हरि ओं मानो महान्तमृतमानो भकमानो क्षियन्तमृतमानो क्षितं मानो बद्धिविदरङ्गमोतमातरङ्गमानो प्रियासन्नो रुद्र रिरिसः। हरि ओं मानस्तवेतनयो मानो आयुषि मानो गोषुमानो श्रीरिसः मानो विधान रुद्र भामिनो बदिह विस्मन्त सदमित्वा हवामहे। हरि ओं नमो हिरण्यबाहुदेशेनान्यदिदं जगतये नमो। नमो वृक्षेभ्यः हरिकेशेभ्यः पशूनां पतये नमो। नमः शिष्टेन्द्राय निशिमते पथिनां पतये नमो। नमः हरिकेशाय परिदिनकृष्णानां पतये नमो। नमः बभुषाय। हरि ओं नमो बभ्रुषाय व्याधिनेनां पतये नमो। नमः भवस्य हेतये जगतां पतये नमो। नमः रुद्राय तताय नक्षत्राणां पतये नमो। नमः सुताय हनत्रैवनानां पतये नमो। नमो रोहिताय। हरि ओं नमो रोहिताय तमतये वृक्ष्याणां पतये नमो। नमः भ्रुवन्तजे बलारीश्वस्तुताङ्गुषधीनां पतये नमो। नमः मन्त्रिणे वाणिजाय गभ्याणां पतये नमो। नमः उजैर्घोषाय क्रन्दयदेवतीनां पतये नमो। नमः कृष्णाय त्वया। हरि ओं नमः कृष्णाय त्वया धावते सत्त्वानां पतये नमो। नमः सहमानाय निर्व्याधिनव्याधिनीनां पतये नमो। नमः निसङ्गिणे कुकुभाय स्तेनानां पतये नमो। नमः विचरवे परिचरायारण्यानां पतये नमो। नमः वञ्चते। हरि ओं नमो वञ्चते परिवञ्चते दायुनां पतये नमो। नमो निसङ्गे अजुमतिस्वराणां पतये नमो। नमः सुखायिभ्यो जिघागुंसद्भ्यो मुष्णतां पतये नमो। नमः श्रीमद्भ्यो नक्रन्तरद्भ्यो चिन्तूतिनां पतये नमो। हरि ओं नमः उष्णे सिंहगिरिजराय गुरुञ्जानां पतये नमो। नमः ईशुमद्भ्यो धन्वायिभ्यो चवो नमो। नमः तन्मानेभ्यो पतितधामेभ्यो चवो नमो। नमः आयसद्भ्यो सद्भ्यो चवो नमो। नमः विष्णुसद्भ्यो। हरि ओं नमः विष्णुसद्भ्यो विद्युद्भ्यो चवो नमो। नमः सोपद्भ्यो जाग्रतभ्यो चवो नमो। नमः शयानेभ्यो आसीनेभ्यो चवो नमो। नमस्तिष्ठद्भ्यो दापद्भ्यो चवो नमो। नमः सभाभ्यः। हरि ओं नमः सभाभ्यो सभापतिभ्यो चवो नमो। नमः सौभ्यो सौपतिभ्यो चवो नमो। नमः व्याधिनिभ्यो
गणेभ्यो विविध्यन्तिभ्यो च वो नमो नमो गणाभ्यो संहृतिभ्यो च वो नमो नमो गणेभ्यो हरि ओम नमो गणेभ्यो गणपतिभ्यो च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यो च वो नमो नमो वृषेभ्यो वृषपतिभ्यो च वो नमो नमो विरुदेभ्यो विश्वरूपेभ्यो च वो नमो नमो सेनाभ्यो ओम नमो सेनाभ्यो सेनानीभ्यो च वो नमो नमो रथिभ्यो रथिभ्यो च वो नमो नमो क्षत्रुभ्यो संग्रहितुभ्यो च वो नमो नमो मोहोभ्यो अर्कवेभ्यो च वो नमः हरि ओम नमः शिवाय ओम नमस्तक्षेभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यो कर्मारेभ्यो च वो नमो नमो निषादेभ्यो पुञ्जितेभ्यो च वो नमो नमः सुनेभ्यो मृगयेभ्यो च वो नमो नमः शुभ्यः हरि ओम नमः शुभ्यो सोपतिभ्यो च वो नमो नमो भवाय च रुद्राय च नमः सर्वाय च वसुमतये च नमो निरग्रीवाय च सिद्धिकण्ठाय च नमः कवर्तिने हरि ओम नमः कवर्तिने च विप्तवेशाय च नमः सहस्राख्याय च शतधन्वने च नमः गिरिजयाय च शिविविष्टाय च नमो विरुष्टाय च सुमते च नमः स्वाय हरि ओम नमः स्वाय च वामनाय च नमः बृहते च वर्ष्योसे च नमः वृद्धाय च सवृधये च नमो उग्राय च प्रथमाय च नमो आसवे हरि ओम नमो आसवे चाजिराय च नमः शीघ्राय च शिव्याय च नमः ओवाय च वसन्नाय च नमो नादेयाय च दिव्याय च हरि ओम नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च वरदाय च नमः मध्यमाय च प्रगल्भाय च नमः जघन्याय च उद्धन्याय च नमः शुभ्याय हरि ओम नमो शुभ्याय च प्रतिशद्ध्याय च नमः जम्याय च नमः क्षम्याय च नमः शोच्याय च वसन्याय च नमः उर्वर्ज्याय च खल्याय च नमः वन्याय हरि ओम नमः शिवाय ओम नमो वन्याय च दक्ष्याय च नमः श्रवाय च प्रतिशवाय च नमः सुसेनाय च सुरथाय च नमः सुराय च विविधेन च नमः बलमिने हरि ओम नमः वल्लमिने च कविचिने च नमः वर्मिने च विरुधिने च नमः सुताय च सुतसेनाय च नमः दुन्दुभ्याय च हनन्याय च नमः धृष्णवे हरि ओम नमः धृष्णवे च प्रमृषाय च नमः निसंगिने च सुधिमते च नमः तीक्ष्णे स्वरजायुधेन च नमः स्वायुधाय च सधन्वने च हरि ओम नमः स्तुत्याय च पथ्याय च नमः कट्याय च निप्याय च नमः कुल्याय च सरस्याय च नमः नादेयाय च वैशंत्याय च नमः कुप्याय हरि ओम नमः कुप्याय च वट्याय च नमः विद्र्याय च तप्याय च नमः मेघ्याय च नमः विद्युत्याय च नमः वर्ष्याय च वर्ष्याय च नमः वात्याय हरि ओम नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च
वास्तुपाय च नमः सोमाय च रुद्राय च नमः ताम्राय चारुणाय च नमः संगवे ओं नमः संगवे च पशुपतये च नमः उग्राय च भीमाय च नमः उग्रवधाय च दुर्वधाय च हम नमः हंत्रे च हनियसे च नमः वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय ओं नमः संभवाय च मयो भवाय च नमः शंकराय च मयोस्कराय च नमः शिवाय च शिवतराय च हरि ओं नमः पर्ज्याय चावध्याय च नमः प्रतोराय च तोरणाय च नमः तिथ्याय च कुल्याय च नमः ससप्याय च धन्याय च नमः शिवत्याय ओं नमः शिवत्याय च प्रवाहर्ज्याय च नमः किंशिलाय च क्षयणाय च नमः कपर्दिने च भूलस्थेय च नमः इरिण्याय च प्रपत्याय च नमः वृज्याय ओं नमः वृज्याय च गुष्ट्याय च नमः तल्प्याय च गह्याय च नमः हृदयाय च निवेश्याय च नमः कष्ट्याय च गुह्यरष्टाय च नमः शुष्काय हरि ओं नमः शुक्ष्याय च हरित्याय च नमः पागुंसव्याय च रजस्याय च नमः लोप्याय च लप्याय च नमः उर्वर्ज्याय च सुर्व्याय च नमः पर्णाय हर हर महादेव ओं नमः पर्णाय च पूर्णासदाय च नमः उत्कर्माणाय च विघ्नते च नमः खिदते च प्रखिदते च नमः ईशोकोद्भ्यो धनुष्कोद्भ्यो च नमो नमः भकरिकेभ्यो देवानागुं हृदयभ्यो नमः विष्णुकतेभ्यो नमः विष्णुकतेभ्यो नमः आनीहतेभ्यो हरि ओं नमः शिवाय ओं द्रापे अन्धस्ते ते द्रव्यलोहित असंगजानामे सांगोसुनामं वेमारुमोचनं किंचन मम हरि ओं ओं इमा रुद्राय तवसे कपर्दिने क्षयधीराय प्रभरामहे मतिस्तधाः समस्तद्विपदे चतुष्पदे ओ विश्वं कृष्णं ग्रामे अस्मिन् ननातुरम् ओं जाते रुद्र शिवातनुः शिवा विश्वाहरे सजी शिवारुतस्य भेषजी तयानो मृजीवसे हरि ओं ओं परिणो रुद्रस्य हेति वृत्तो परित्वेषस्य दुर्मतिरघायो अवस्थिरामघवस्यो तनसो निरतस्तो गायतनयाय मुरोः हरि ओं विलोष्टमसीम तमसी ओ नः सुमना भवत्तरमे वृक्ष्याय धन्निधाय कृतिं वसानं आचारव्याकं विघ्रदागहि हरि ओं विकीरुद्रो विरोहितो नमस्ते अस्तु भगवः दस्ते सहस्रं हेतयोन्यः अनन्तं भवन्तुदाः हरि ओं सहस्राणि सहस्रशो बाहुस्तव हेतयोः दशामिशान भवत भववः प्राचीनामुखाकृधि हरि अंगसंख्याता सहस्राणि धीरुद्राभिभुञ्जां तेषागुं सहस्रयोजने अवधन्वानि तनमसि हरि अस्मिन्नन्तर्नवै अन्तरिक्षे भवाब्धि तेषागुं सहस्रयोजनवधन्वानि तनमसि हरि अम्योग्रीवासितिगण्डा दिवं रुद्रापासिता तेषागुं सहस्रयोजने अवधन्वानि तनमसि हरि ओं योग्रीवासितिगण्डा सर्वाभोक्षमाचरा तेषागुं सहस्रयोजने अवधन्वानि तनमसि हरि ओं देवलोकेषु स्मिञ्जरा योग्रीवालोहिता तेषागुं सहस्रयोजने अवधन्वानि तनमसि हरि ओं देवभूतानामधिपतयो विकिशाखकपर्दिन तेषागुं सहस्रयोजने अवधन्वानि तनमसि हरि ओं देवोत्थाङ्गुतिवैलो वृन्दा अयुध्योधः तेषागुं सहस्रयोजने अवधन्वानि
विजोदने योधमाने नमः हरि ओम गन्नेषु विवदन्ति भद्रेषु विवदोधान यागुं सहस्र योजने योधन्वाने नमः हरि ओम देवतावन्तश्च भूया गुं